परोपाय नमः ओम श्री सदरवे नमः ओम श्री परमात्मने नमः ओम अस्य श्रीमद् भागवद्गीता माला मंत्रस्य भगवान वेदव्यास ऋषि अनुष्टुप चंद्रा श्रीकृष्ण परमात्मा देवता अशोचानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे इति बीजम् अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि माशुच इति कीलकम् ध्यानम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनम् योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं धृतराष्ट्र धर्मक्षेत्रे कुरुक्षेत्रे समवेता युयोत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत् सञ्जय सञ्जय उवाच पश्यैतां पाण्डुपुत्राणाम् आचार्य महतीं च द्रुपदपुत्रेण तव शिष्येण धीमता अन्ये च भव शूरा मदर्थे त्यक्तजीविता नानाशस्त्रप्रणाः सर्वे युद्धविशारदा युद्धविशारदाः वाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितम् सीदन्ति मम गात्राणि च परिशुष्यति विपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संसृते हस्तात् त्वक्चैव चैव परिदह्यते न च शक्नोम्यवस्थातुं च मे मनः ी भगवान् उवाच कुतस्त्वाकशमलमिदम् विषमे समुपस्थितम् अनार्यजुष्टम् अस्वर्गम् अकीर्तिकरमर्जुन क्लैब्यमास्मकमपार्थ नैतत्त्वय्युपपद्यते क्षुद्रं हृदयदौर्बल्यं त्यक्तो तिष्ठ परन्तप कार्पण्यदोषोपहतस्वभाव पृच्छामि त्वां धर्मसमूढचेता यच्छ्रेयः स्यान्निश्चितं तन्मे शिष्यस्तेऽहं शाधिमाम् त्वां प्रपन्नम् चिन्नन्ति शस्त्राणि नैनन्दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः कर्मण्येवाधिकारस्ते फले मा फलेषु कदाचन मा कर्मफलहेतुर्भोः मा ते सङ्गोऽस्त्वकर्मणि सर्वद्वाराणि संयम्य मनोरुधिनिरुद्य च मूर्ध्ज्ञादायात्मनः प्राणम् आस्थितो योगधारणा ॐमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम् ऊर्ध्वमूलमदशाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवे न तद्भासयते सूर्यो न शशाङ्को न पावकः यद् गत्वा न निवर्तन्ते तद्धाम परमं मम अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय संभवामि युगे युगे यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् धर्मस्य तदात्मानं सृजाम्यहम् संन्यास कर्मयोगश्च निश्रेयसकरा उभौ तयोः कर्मसन्न्यासात् कर्मयोगो विशिष्यते पश्य मे पार्थरूपाणि शतशोतसहस्रशा नानाविधानि दिव्यानि नानावर्णाकृतीनि च शाश्वती सुचीना श्रीमतांगे योग भ्रष्टो हि ज्ञानमस ज्ञा ध्यान विशिष्य ध्याना कर्मफल्याग त्यागा शांति अन समशत्रोच मित्रेच तथा मानापमानयो हो शीतोष्ण सुख दुखेशु समसंध विवर्जितः ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धाना मत परमा भक्तास्ते तीव प्रिया अर्जुन उवाच नष्टो मोह स्मृतिर्लब्ध्वा त्वत्प्रसादान्मयाच्युत स्थितोऽस्मि संदेह करिष्ये वचनम् तव संजय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भव ध्रुवानि धर्म एकं शास्त्रं देवकीपुत्रगीतम् एको देवो देवकी एव एको मन्त्रस्तस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेवा ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे केचन सङ्कीर्णश्लोका हरि नमः हरिये नमः हरि